एकदन्ताय नमः। ॐ गजकर्णिकाय नमः। ॐ विकटाय नमः। विघ्नराजाय नमः। मगेतवे नमः। गणाध्यक्षाय नमः। गणाधिपाय नमः। फालचन्द्राय नमः। ॐ गजाननाय नमः। ॐ शूर्पकर्णाय नमः। ॐ स्कन्दपूर्वजाय नमः। धिप्रदायकाय नमः। प्रयुक्तवरस एकविंशति पत्राणि समर्पयामि। नमो प्रभुपतये नमस्ते अस्तु लंबोदराय एकदंताय विघ्न विनाशिने स्वरसुताय श्रीवरदमूर्तये नमो नमः। लंबोदरश्च विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः सर्वशैतानि नामानि यत्पठेत् शृणुयादपि। विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। कर्पूरनाना साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्टिं राज्यं महाराज्यमाधिपत्यं। हर हर महादेव हर। जय बोलो गणपति महाराज की। फालचन्द्रो गजाननः वक्रतुण्ड शूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यत्पठेत् शृणुयादपि। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। वर्षे वर्षे प्रयुक्त वरसिद्धि विनायक स्वामिने नमः। वेदोक्त सुवर्ण दिव्य मंत्र पुष्पांजलिं समर्पयामि। आत्म प्रदक्षिण नमस्कारान् समर्पयामि। यजमान्यायजमानस्य पुण्गुणोल्लगोत्रोद्भवस्य चन्द्रबाबुनायुण्नामधेयस्य धर्मपत्याः भुवनेश्वरी नाम्नाः दम्पत्योः आयुरारोग्य ऐश्वर्य पुत्र पौत्राभिवृद्धिरस्तु। शरीरेण संपूर्ण शरीर आरोग्यता सिद्धिरस्तु। अमरावती नगरेण शांति सुस्थिरता सिद्धिरस्तु। अखंड दिग्विजय निर्माण सिद्धिरस्तु। पोलवरं जातीय प्राजेक्ट व्यवहारेषु सर्व प्रतिबंधक निवृत्ति द्वारा अखंड दिग्विजय सिद्धिरस्तु। क्षिप्रमेव निर्माण सिद्धिरस्तु। राष्ट्रेण अतिवृष्टि निवारण सिद्धिरस्तु। सुवृष्टि सिद्धिरस्तु। सर्वशत्रु पीड़ा परिहार द्वारा राजद्वारे राजमुखे सर्वदा दिग्विजय सिद्धिरस्तु। राष्ट्र शांति सुस्थिरता परिपालना सिद्धिरस्तु। सर्वोपद्रवनाशनास्तु। यजमानस्य कुमारस्य पुण्गुणोल्लगोत्रोद्भवस्य लोकेश नामधेयस्य धर्मपत्याः ब्रह्माणी नाम्नाः दंपत्योः आयुरारोग्य ऐश्वर्य पुत्र पौत्राभिवृद्धिरस्तु। यजमानस्य पौत्रस्य देवांशु नामधेयस्य
ఆయుష్యాభివృద్ధిరస్తు ఉన్నత విద్యా పఠన యోగ్యతా ప్రాప్తిరస్తు మేధా సిద్ధిరస్తు లోకా సమస్త సుఖినో భవంతు పర్యాప్య అనంతరాయ సర్వస్తోమోతిరాత్ర ఉత్తమమహద్భవతి సర్వస్యాప్యై సర్వస్య జిత్యై సర్వదేవతేనాప్నోతి సర్వం జయతి దేవదేవ్యాః అనంత అనంత భోగో అస్తు. ఇక్కడ కూర్చుంటే ఒక్క నిమిషం ఆశీర్వదనం చేసిస్తాం.